श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। तस्मै रामानुजार्याय नमः परमयोगिने यश्रुतिस्मृतिसूत्राणाम् अन्तर्ज्वरमशीषमत्। श्रीवेङ्कटेशं करिशैलनाथं श्रीदेवराजं घटिकाद्रिसिंहं कृष्णेन साकं यतिराजमीडे स्वप्ने च दृष्टान् मम देशिकेन्द्रान्। यतीश्वरं प्रणम्याहं वेदान्तार्यं महागुरुं करोमि बालबोधार्थं यतीन्द्रमतदीपिकाम्। यतीन्द्रमतदीपिकायां क्रमप्राप्तः लक्षणदोषत्रयविचारः एवञ्च कारणपदार्थविवेचनम्। ततोप्यग्रे अन्येषां मतानुगुणत्वेन रूपेण उच्यमानं प्रमाणलक्षणं न हि सर्वैः अपि आदर्तुं शक्यते इति च उपपादयिष्ये। यथा पूर्वम् असाधारणधर्मः लक्षणं भवति, यश्च असाधारणधर्मः अव्याप्त्यतिव्याप्त्यसम्भवरूप दोषत्रयशून्यः अपि भवति इति तु उपपादितम्। का नाम अव्याप्तिः? लक्ष्यैकदेशे लक्षणस्य अवर्तनमव्याप्तिः। यथा गोः कपिलत्वं लक्षणम् इत्युच्यते चेत् तत् कपिलत्वं रक्ते गवि न भवितुमर्हति, श्वेते गवि न भवितुमर्हति। अतः लक्ष्ये एव गोसामान्ये एव एकस्मिन् गणे रक्तगोषु कपिलत्वस्य अव्याप्तिः व्याप्तिः न भवति। गवि गोलक्षणं न सम्पद्यते इत्यर्थः एकस्मिन् भागे। एवमेव लक्ष्याद् अन्यत्र वर्तमानत्वम् अतिव्याप्तिः लक्ष्याद् बहिः अपि भवति। लक्ष्यागौः लक्ष्याद् बहिः तद्भिन्ने महिषादौ अपि भवति शृङ्गित्वम्। अतः शृङ्गित्वं गोर्लक्षणं न भवितुमर्हति अतिव्याप्तिरूपदोषग्रस्तत्वात्। लक्ष्यसामान्ये एव कुत्रापि न भवति चेत् तदानीम् असम्भवः। गौः लक्ष्या, लक्ष्यभूतासु गोषु कुत्रापि इदं लक्षणं न सम्भवति। तदानीम् एकशफवत्वं लक्षणत्वं न भजते इत्युपपादयन्ति। सर्वाः गावः द्विशफवत्यः, शफद्वयं भवति, खुरः यो भवति तत्र पादे, तत् खुरद्वययुक्तत्वमेव तस्य लक्षणं।
एकशफः खुरः नाम शफः एकशफः पूर्णरूपेण पादः एवं रूपेण भवति तत् अश्वस्य कृते गर्दभानां कृते च भवति अस्य तु द्विशफवत्वं लक्षणम् अतः एकशफवत्वं गोसामान्ये एव गवि एव कुत्रापि न सम्भवति अतः असम्भवः तत्र दोषः अतः एकशफवत्वं लक्षणं न भवति दोषग्रस्तत्वात् अत्र वेदान्तग्रन्थे न्यायग्रन्थे तु गोः शृङ्गित्वादिलक्षणम् उदाहरणरूपेण उपादाय समन्वयः कृतः खलु तदेव अत्रापि अध्यात्मग्रन्थः इत्युक्त्वा अत्रत्यमेव विभिन्नम् एकम् उदाहरणं प्रदाय प्रदर्शयति उपपादयति यथा जीवो गुणत्रयवश्यः इत्युक्ते अव्याप्तिः ज्ञानगुणकः इत्युक्ते अतिव्याप्तिः विषयः इत्युक्ते असम्भवः जीवः गुणत्रयवश्यः इति वदामः चेत् गुणत्रयं किं सत्वं रजः तमः सत्वरजस्तमोरूपगुणत्रयवश्यत्वं प्रकृतेः भवति न तु जीवस्य जीवोपि प्रकृतावेव अन्तर्भूतः तत्र सन्देहो नास्ति गुणत्रयवश्यः जीवः इत्येवं रूपेण उच्यते चेत् प्रकृत्यन्तर्भूतः योऽयं जीवः तत्कृते तु भवितुमर्हति परन्तु प्रकृतेर्बहिर्विद्यमानः योऽयं मुक्तः जीवः ये च नित्याः जीवाः तेषां कृते तु गुणत्रयवश्यत्वं न सम्भवति खलु अतः गुणत्रयवश्यत्वरूपं लक्षणं जीवस्य कृते उच्यते चेत् बद्धजीवे एव सम्भवति मुक्ते नित्ये च जीवे अस्य लक्षणस्य समन्वयः न भवितुमर्हति अतः लक्षणमिदं पूर्णरूपेण व्याप्तं न अतः अव्याप्तिः दोषः मास्तु ज्ञानगुणकः जीवः इति वदामः ज्ञानं गुणः यस्य सः ज्ञानगुणः क इति स्वार्थकप्रत्ययः ज्ञानगुणकः जीवः ज्ञानगुणकत्वं जीवस्य लक्षणम् इति वदामः चेत् ज्ञानगुणकत्वं तु जीवे भवति ज्ञानगुणकत्वं परमात्मनि अपि अस्ति ज्ञानं गुणः यथा अस्मत्कृते तत्कृते अपि भवति आत्मा ज्ञानगुणकः ज्ञानस्वरूपः अपि अहं जानामि अहं स्वतः अपि ज्ञानस्वरूपः एवं परमात्मा अपि ज्ञानस्वरूपः ज्ञानगुणकश्च तदीये ज्ञाने वयं सर्वेपि विषयभूताः तदीयं स्वरूपमेव ज्ञानम् अतः यदि केवलं ज्ञानगुणकत्वम् इति वदामः ज्ञानगुणकत्वं जीवस्य लक्षणं भवितुमर्हति जीवात् भिन्ने सर्वथा भिन्ने परमात्मनि अपि इदं लक्षणं सम्भवति इति अतिव्याप्तिः दोषः अतः ज्ञानगुणकत्वं जीवस्य लक्षणं न भवितुमर्हति अतिव्याप्तिरूपदोषग्रस्तत्वात् अस्तु जीवः कः इति चेत् चक्षुर्विषयः जीवः चक्षुर्ग्राह्यः जीवः यथा वयं सर्वेपि चक्षुषा गृहीतुं शक्नुमः चक्षुषा वयं गृहीतुं शक्नुमः इति चेत् अस्माकं शरीरमेव जीवः तु शरीरात् सर्वथा भिन्नः इन्द्रियेभ्यः अन्यः बुद्ध्यपेक्षयापि अन्यः
आन्तरिन्द्रियं मनः तदपेक्षयापि भिन्नः न केवलं तावदेव अस्माकम् उच्छ्वासनिश्वासादिकारणभूतप्राणवायुः यो वर्तते तदपेक्षयापि अयं जीवः भिन्नः। अतः जीवः न हि चक्षुषा गृहीतुं शक्यः। यत्र रूपं भवति तत् चक्षुषा गृहीतुं शक्यं, जीवे न हि रूपं भवति। पाञ्चभौतिकेषु पदार्थेषु रूपं भवति, न तु जीवे रूपं भवितुमर्हति। अतः निरूपत्वात् चक्षुर्ग्राह्यं न भवति। अतः चक्षुर्ग्राह्यत्वं कस्मिन्नपि जीवे न सम्भवति, न मुक्ते न नित्ये नापि बद्धे। अतः जीवः चक्षुर्विषयः इत्युक्ते असम्भवः दोषः। चक्षुर्विषयत्वं जीवस्य लक्षणमित्युक्तं चेत् असम्भव एव भवति। एवं प्रमाकरणत्वं प्रमाणस्य लक्षणम् इति यदुक्तं, प्रमाकरणत्वरूपं लक्षणमिदं यदस्ति तत् यथार्थज्ञानं प्रति असाधारणकारणत्वरूपं तत् प्रमाणे एव सम्भवति, नान्यत्र कुत्रापि। तत्र न अव्याप्तिः दोषः, न अतिव्याप्तिः दोषः, नापि च असम्भवो दोषः। एतादृशदोषत्रयरहितत्वात् अयमसाधारणधर्मः प्रमाकरणत्वरूपः यथार्थज्ञान असाधारणकारणत्वरूपः रूपं लक्षणं सुस्थं दोषरहितम् इत्यर्थः। अतः दोषत्रयरहितः असाधारणधर्मः लक्षणम् इत्येतत् सिद्धं भवति इत्यर्थः। एतादृश उक्तदूषणत्रय अभावात् प्रमालक्षणं सुस्थम्। प्रमालक्षणम् उक्तम् प्रमाया नाम यथार्थज्ञानं यथावस्थितव्यवहारानुगुणज्ञानकरणत्वम् इत्यर्थः। यथावस्थितव्यवहारानुगुणं ज्ञानं प्रमा इत्युक्तं। प्रमाकरणं प्रमा इत्युक्तत्वात् प्रमायाः करणम् इत्युक्तं खलु। यथावस्थितव्यवहारानुगुणज्ञानस्य कृते करणं, तर्हि किं नाम करणं? करणस्य स्वरूपं किम् इति चेत् तद्वक्ति। करणं नाम साधकतमं करणम्। व्याकरणसूत्रमपि साधकतमं करणम् इत्येव वक्ति। तदनन्तरं किं नाम साधकतमम् इत्युक्तौ अतिशायितं साधकं साधकतमम्। साधकानि बहूनि, साधकं कारणपर्यायं, साधकतमं नाम कारणतमम् इत्यर्थः। एकस्य कार्यस्य कृते कारणानि बहूनि भवन्ति। बहूनां कारणानां मध्ये यत् अतिशयितं कारणं तदेव करणम्। अतिशयितं कारणमेव साधकतमम् इत्युच्यते। साधकतमम् इत्यत्र तमप्रत्ययः प्रोक्तः। तत्र अष्टाध्याय्यां सूत्रे अतिशायने तमविष्ठनौ इति सूत्रम्। अतिशायने तमभिष्ठनौ इति सूत्रस्य आधारेण अतिशायितरूप अर्थ उपपादनसमये तमप्रत्ययः आयाति। साधकतमः तमप्रत्ययः बहुषु एकः इति उपपादनेपि भवति, अतिशायितः इति उपपादनेपि भवति। अतिशायितः इति उपपादनसमये अतिशायिते तमभिष्ठनौ इत्याकारक
अष्टाध्यायी सूत्रस्य आधारेण तम प्रत्ययः आयाति। तदानीम् अतिशायितम् इत्याकारक अर्थ उपपादनार्थं तमप्रत्यययोजनेन साधकानि कारणानि तेषु अतिशायितं साधकतमं कारणतमम् इत्यर्थः। तादृश अतिशायितं साधकं कारणानां मध्ये अत्यन्तं मुख्यं प्रधानं तद्विना कार्यं न सेत्स्यति इत्येवं रूपेण विद्यमानं तत्र तत्र अतिशयं प्राप्नोति। अर्चकानां मध्ये मुख्य अर्चकः, कार्याणि होतॄणां मध्ये मुख्यः होता। एवं यत्र यत्र तद्विना कार्यं न सेत्स्यति तत् अतिशायितत्वं प्राप्नोति। यज्ञादिषु अध्वर्युः यस्य कार्यस्य मुख्यत्वं प्रधानं तदाधारीकृत्य तत् निर्णीयते। अर्थव्यवहार आधारेण भवति चेत् तदानीं यजमानः मुख्यः। कार्यस्य अनुष्ठानं चेत् तदानीम् अध्वर्युर्मुख्यः। पुरश्चरणम् इति पुरश्चरणादिषु विधिमत्वं युक्तक्रमेण यज्ञस्य अनुष्ठानं इति चेत् तदानीं ब्रह्मा मुख्यः। एवं तत् यस्य अतिशयः तदाधारेण सः साधकतमः भवति, कारणतमः भवति। इदानीं कारणानां मध्ये अतिशयः इति चेत् यस्य सति कार्यं झटित्येव पूर्णतां याति, अविलम्बेन पूर्णतां याति, तत् कार्यस्य कृते अतिशायितं भवति इति तात्पर्यम्। तदेव साधकतमं भवति इत्यर्थः। अतः प्रमाकरणं प्रमाणं, प्रमा नाम यथार्थज्ञानं, यथार्थज्ञानं नाम यथावस्थितज्ञानं। तो यथावस्थितव्यवहारानुगुणज्ञानं यद्वर्तते तादृशज्ञानोत्पत्तिः यस्य कारणस्य संभवे समुत्पद्यते तद् अतिशायितम् इत्यर्थः। पुरतः घटो वर्तते इति अयं घटः इत्याकारकं ज्ञानं भवेत्। तज्ज्ञानं तदैव उत्पद्यते यदि तत्र पुरतः घटः भवति। वस्तुस्थितिः अपेक्षिता। केवलं वस्तु अस्ति चेत् न भवति, ज्ञानं नोत्पद्यते। वस्तुग्रहणार्थम् इन्द्रियमपेक्षितम्। इन्द्रियम् एवञ्च वस्तु अस्ति चेत् तथापि न भवति। तेन विद्यमानेन वस्तुना घटेन सह मम इन्द्रियस्य सम्बन्धः सन्निकर्षः भवेत्। तादृशसन्निकर्षः योऽयं वर्तते तद्भवितुम् अनुकूलरूपेण अत्र प्रकाशव्यवस्थापि न भवेत्। यदि अनुकूलः प्रकाशः नास्ति तदानीमपि सन्निकर्ष एव न भवति। अतः घटज्ञानं नोत्पद्यते। एतत् सर्वमस्ति चेदपि इन्द्रियं नास्ति चेत् न भवत्येव। अतः सति इन्द्रिये गवाक्षं वा उद्घाट्य प्रकाशमानाय स्वचक्षुषा एव बलात् किञ्चिदिव आलोक्य करेण वा किञ्चिदिव स्पर्शं च कृत्वा
अयं घटः इत्याकारकं ज्ञानम् अवाप्तुं शक्नोति। अतः सति इन्द्रिये अविलम्बेन अयं घटः इति ज्ञानम् उत्पद्यते। अतः इन्द्रियं प्रत्यक्षं तत्सति अविलम्बेन प्रमात्मकज्ञानस्य उत्पत्तेः एतादृशप्रमात्मकज्ञानस्य कृते अयं घटः इत्याकारकप्रमात्मकज्ञानस्य कृते इदम् इन्द्रियं प्रत्यक्षमेव अतिशयितं कारणं भवति। अतः इन्द्रियं प्रमाकरणम् इत्यर्थः, साधकतमम् इत्यर्थः। तदेव उपपादयति। यस्मिन् सति अविलम्बेन कार्यमुत्पद्यते तत् अतिशायितम्। कुलालः, मृत्तिका, चक्रं सर्वं वर्तते। उपलब्धे सति दण्डे चक्रभ्रमणं झटिति घटोत्पत्तिः। तदानीम् अतिशयितकारणत्वं दण्डस्य। दण्डोऽपि अस्ति, मृत्तिका एव नास्ति, तदानीं कार्यं नोत्पद्यते। तदानीं सति मृत्तिकायां दण्डाभावेपि हस्तेन चक्रचालनं कृत्वा कर्तुं शक्नोति। तदानीं ज्ञायते अतिशयितकारणत्वं दण्डस्य न अपि तु मृत्तिकायाः इति। अतः सति मृदि घटः समुद्भवति, अविलम्बेन कार्यमुत्पद्यते। तदानीं मृदः अतिशयितकारणत्वम्, अतः करणत्वं, साधकतमत्वम्, अतः करणत्वम्। एवं प्रमात्मकज्ञानेऽपि यथावस्थितव्यवहारानुगुणज्ञानरूप प्रमात्मकज्ञानेऽपि अतिशयितकारणत्वम् एतेषां त्रयाणां प्रत्यक्षम् अनुमानं शब्दः इत्येतेषाम् अतिशायितकारणत्वं भवति। सत्सु च एतेषु प्रत्यक्षम् अनुमानं शब्दः प्रमात्मकज्ञानम् अविलम्बेन भवति। अतः इमानि प्रमाणानि इत्यर्थः। अतः एतेषां प्रमाणत्वं सिद्धम्। तेन प्रमाकरणं प्रमाणम् इति यल्लक्षणं प्रोक्तमासीत् तत् सिद्धं भवति। कुतः? प्रमाकरणत्वमपि तस्मिन्नस्ति, यथावस्थितव्यवहारानुगुणज्ञानकरणत्वं तत्र वर्तते। न केवलं तावदेव अव्याप्त्यतिव्याप्त्यसम्भवरूपदोषत्रयशून्यञ्च वर्तते। अतः असाधारणधर्मः अयं दोषत्रयशून्यञ्च। एवं करणत्वञ्च कारणानां मध्ये एतस्मिन् सम्भवति। अतः इदं लक्षणं सुस्थम् इत्यर्थः, सिद्धम् इत्यर्थः। केचन अस्य प्रमाणलक्षणस्य उपवर्णनम् अन्यथापि कुर्वन्ति। तद्धिकृत्य कर्तुं तादृशं लक्षणं योग्यं न भवति इत्युपपादयितुं वेदान्तपरिभाषादिषु अद्वैतिभ्यः यत् लक्षणम् उपदर्शितम् अनधिगतार्थगन्तृप्रमाणम् इति, तत् लक्षणं योग्यं न भवति इति कृत्वा तदस्माभिः नाङ्गीक्रियते इति वक्तव्यम्। सामान्यतः प्रमाणं तदेव भवति खलु यत् न ज्ञायते तद् यद् ज्ञापयति तदेव।
अज्ञातस्य अर्थस्य ज्ञापनं बोधनं यत् करोति तदेव प्रमाणं। न अधिगतम् अनधिगतम्, अनधिगतस्य अर्थस्य गंतृ नाम बोध्र इत्यर्थः, बोधनं करोति इत्यर्थः। मत्कृते पुरतः विद्यमानः घटः न अधिगतः। यदा अहं चक्षुषा पश्यामि तदानीं स च घटः अवगतो भवति। अतः अनधिगतस्य तस्य घटस्य बोधकः इदं बोधकम् इदं बोधनम् इदम् इन्द्रियमेव अकरोत्। अतः इन्द्रियम् अनधिगतस्य अर्थस्य गंतृ, अतः तत्प्रमाणं भवति इति एवमेव लक्षणं स्वीकर्तुं शक्यते खलु। किमर्थं करणं प्रमाणम् इत्यादिरूपेण यथार्थज्ञानस्य लक्षणम् अवगत्य अनन्तरं तादृश यथार्थज्ञानस्य कृते इति करणम् इति वक्तव्यम्। सरलं सुलभं च अस्ति खलु। यत् नावगतं तद् गमयति इदम्, अतः इदं प्रमाणम्। अतः अनधिगतार्थगंतृ प्रमाणम् इति भवितुमर्हति इति तदीयम् एकं लक्षणम्। तत्र एवमुक्तं चेदपि एकः दोषः भवति। अनधिगतस्य अर्थस्य गंतृ न अधिगतम् अनधिगतम्। एक बजे के बाद अनधिगतस्य अर्थस्य गंतृ अनधिगत अर्थगंतृत्वम् इति खलु उच्यते। इदानीं शुक्तिकायाम् इदं रजतम् इति ज्ञानं। तत्रापि अनधिगतस्य अर्थस्यैव गमनं भवति, ज्ञानं भवति। इदं रजतमिति ज्ञानं पूर्वं नासीत्, इदानीम् अवाप्नोति। अनधिगतार्थगंतृ प्रमाणमिति चेत् तदपि अनधिगतार्थगंतृ। तदानीम् एकं परिष्कारं करोति स एव धर्मराजाध्वर्युः। अनधिगत अबाधितार्थगंतृ प्रमाणम् इति। अधिगतं न भवेत्, बाधितमपि न भवेत्। शुक्तिकायाम् इदं रजतमिति ज्ञानं यदस्ति तत्र बाधः भवति, अतः तत् बाधितं ज्ञानम्। अतः अनधिगतम् अबाधितं च अर्थं यद्गमयति तत् प्रमाणम् इत्येवं रूपेण सः एकं लक्षणम् अनधिगत अबाधितज्ञानं प्रमा इत्युक्त्वा अनधिगत अबाधितज्ञान गंतृ प्रमाणम् इत्येवं रूपेण प्रमाणलक्षणम् उपपाद्यते। तदानीं तत्र सामान्यरूपेणैव तस्मिन् लक्षणे दोषः अस्ति। तद्दोषमेव साक्षात् वयं दर्शयितुं शक्नुमः। एकं ज्ञानं धारावाहिज्ञानम् इति। धारावाहिज्ञानमिति चेत् अयं घटः अयं घटः अयं घटः इत्याकारकं ज्ञानं। धारावाहिज्ञानम् अस्माभिः अङ्गीकर्तव्यमेव। धारावाहि स्मरणमपि अस्माभिः वेदान्तिभिः अङ्गीक्रियते।
अङ्गीकर्तव्यमपि सर्वैरपि। परमपुरुषस्य उपासनमेव तादृशम्। परमपुरुषस्य तस्य दिव्यमङ्गलविग्रहदर्शन अनन्तरम् अनुस्यूतरूपेण तस्य स्मरणं कुर्मः। शङ्खचक्रगदाधरः तादृशः परमपुरुषः, तस्य वारं वारम् अनुसन्धानम् अनुस्मरणं, तदपि तैलधारावदविच्छिन्नस्मृतिसन्ततिः, तदानीमेव तद्ध्यानम् इति भवति। एवं रूपेण अनुस्यूतस्मरणं न भवति चेत् ध्यानमेव न। अनुस्यूतं स्मरणं कदा सिद्ध्यति इति चेत् स्पष्टप्रतिपत्तिः अस्ति चेत्। स्पष्टप्रतिपत्तिः अपि कदा भवति इति चेत् वारं वारं परमपुरुषस्य दिव्यमङ्गलविग्रहस्य दर्शनेन। अत एव सायं प्रातः परमपुरुषस्य दर्शनार्थं वारं वारं मन्दिरं गच्छन्ति। मन्दिरात् साक्षात्कृतस्य तस्य परमपुरुषस्य अनुसन्धानार्थं, हृन्मानसे अनुसन्धानार्थं स्वीयं स्वार्थं च स्वकीयं यजनं पूजनादिकम् आराधनादिकं पञ्चकालपरायणो भूत्वा यशः करोति, अनुतिष्ठति। वारं वारं पश्यति, अनुसन्धानं करोति, अत एव सततसंस्मरणमपि भवति, अन्यथा तु न। अनधिगतार्थगन्तृज्ञानम् इत्युच्यते चेत् धारावाहिज्ञाने प्रथमज्ञानमेव अनधिगतार्थगन्तृ। प्रथमज्ञानमेव अनधिगतार्थम् अबाधितं च ज्ञानं। द्वितीयं ज्ञानम् अबाधितं परन्तु अनधिगतं न, पूर्वं ज्ञातमेव। एवं धारावाहिज्ञाने प्रथमं ज्ञानं विहाय अन्यत् सर्वमपि प्रमाणमेव न स्यात्, प्रमा एव न स्यात् अधिगतार्थत्वात् इति अस्माभिः प्रत्युत्तरं न देयम्। तन्मते एव तद्मतस्थैः एव तल्लक्षणं निरस्तम्, तत्तद्वादिभिः एव निरस्तत्वात्। तत् प्रमाणं न भवति। अतः अनादरणीयं तल्लक्षणं। सत्यं खलु। दोषभूयिष्टं लक्षणमायाति चेत् तत् कः अङ्गीकरोति? अतः धर्मराजाध्वर्यो प्रभृतिभिः वेदान्तपरिभाषादिषु प्रदर्शितं च इदम् अनधिगतार्थगन्तृप्रमाणम् इत्यादिकं तु तत्तद्वादिभिः एव निरस्तत्वात् अनादरणीयम् इत्यर्थः। अन्ततो गत्वा तल्लक्षणं धारावाहिज्ञाने नायाति चेत् अव्याप्तिदोषभूयिष्ठम् इत्यर्थः। अतः अव्याप्तिदोषभूयिष्ठत्वात् दोषयुक्तलक्षणं कः स्वीकरोति? अतः तत्तद्वादिनः एव तस्य निरसनं कुर्वन्ति। अस्मत्कृते तु सुलभं जातं, तन्न स्वीकर्तव्यम् इति प्रमालक्षणम् इदं सुस्थम् इत्युपपाद्य प्रमायाः करणरूपेण विद्यमानं यत् प्रमाणं वर्तते, प्रमाणप्रमेयभेदेन द्विधा भिन्नम् इत्युक्तमासीत् खलु। प्रमाणानि त्रीण्येव यथार्थज्ञानकारणभूतानि, करणभूतानि, असाधारणकारणभूतानि। अतिशायितकारणभूतानि इमानि त्रीण्येव। प्रत्यक्षं
अनुमानम् एवञ्च शब्दः इति। प्रत्यक्षम् इन्द्रियम् अक्षं प्रति प्रत्यक्षम् इन्द्रियम् इत्यर्थः। प्रमायाः यथार्थज्ञानस्य कृते साधनानि इमानि इन्द्रियाणि पञ्च ज्ञानेन्द्रियाणि एवम् अन्तरिन्द्रियं मनः। प्रमा इत्युक्तत्वात् ज्ञानं ज्ञानस्य साधनम् इत्युक्तत्वात् ज्ञानेन्द्रियाण्येव ग्राह्यानि न तु कर्मेन्द्रियाणि। एवम् अनुमित्यात्मकं ज्ञानं तत्कृते अनुमानं प्रमाणम्। अनुमीयते अनेन इति अनुमानं तदेव व्याप्तिज्ञानम् इत्यपि उच्यते। एवं शाब्दबोधः शब्दात् यो बोधः समायाति सः शाब्दबोधः। शाब्दः तत्कृते करणं शब्दः इति त्रीणि प्रमाणानि त्रीण्येव इति एवकारेण अवधारणं करोति। नाम ततोप्यधिकं न इति। यतोहि ततोप्यधिकमपि अन्ये दार्शनिकाः अङ्गीकुर्वन्ति। प्रत्यक्षेण सह अनुमानमपि एकम् अतिरिक्तं प्रमाणम् उपमानमपि अनुमानेन सह उपमानमपि एकम् अतिरिक्तं प्रमाणम् इत्येवं रूपेण नैयायिकाः अङ्गीकुर्वन्ति। उपमीयते अनेन इति उपमानम् इति। उपमा सादृश्यं सदृशता सादृश्यज्ञानस्य आधारेण सत्यं सादृश्यमाधारीकृत्यैव बहुत्र व्यवहारः प्रचलति। एकरीत्या तु वक्तव्यं चेत् 90% सादृश्याधारितमेव व्यवहारादिकं चलति। अत्रैव उपविश्य कश्चित् जर्मनी देशस्य किमपि विवरणादिकम् उपपादयति चेदपि अर्धघण्टापर्यन्तं तद्देशस्थं किमपि विषयादिकम् उपपादयति चेदपि वयम् आनन्देन पूर्णरूपेण बोधो अभोत् इत्येवं रूपेण तावत्पर्यन्तं तत् शृणुमः अवगच्छामः। न हि कदापि जर्मनी देशः तेनापि दृष्टः वक्ता नापि च श्रोतृभिः तथापि बोधो भवति। तद्देशस्य नाम एकं वारं वारं कथयन् बोधयति। यदा यदा तच्छब्दप्रयोगं करोति तदा तदा तद्देशविषयकबोधस्तु एतत् कृते भवति। कथमिति चेत् तत् सादृश्यज्ञानाधारितमेव। अस्माकमेव दिल्ली कल्कत्ता अथवा बेङ्गलूरु आहोस्वित् मुम्बापुरी इत्येवं रूपेण विद्यमानं विशिष्टम् एकं नगरादिकं नगरप्राङ्गणादिकं मनसि विभाव्य तत्सदृशम् एकं मनसि विभाव्य तज्जर्मनी इत्येवं रूपेण वयम् अवगच्छामः। तदानीं सादृश्यज्ञानस्य आधारेण बोधो भवति एतत् सदृशमिदं। यथा प्रसिद्धम् उदाहरणादिकं गोविषये गवयविषये वदन्ति गोसदृशो गवयः इति। तदेव सर्वत्रापि। अतः उपमानमपि एकम् अतिरिक्तमेव प्रमाणं भवति इति नैयायिकाः उपमानस्य व्याप्तिमालोक्य अर्थबोधनविषये व्यवहारबोधनविषये तदीय व्याप्तिमालोक्य तत्कृते अतिरिक्तप्रमाणस्थानम् एकं प्रदाय 4 प्रमाणानि इत्येवं रूपेण नैयायिकाः उपपादयन्ति। तद्भवतु नाम 4 प्रमाणानां मध्ये केचन न्यूनताम् अङ्गीकुर्वन्ति वदन्ति। एकमेव प्रमाणम् इति चेत् चार्वाकः प्रत्यक्षमेकमेवेति चार्वाकः प्रत्यक्षमेव प्रमाणम्
तद्भिन्नं सर्वमपि अतिरिक्तं किमपि प्रमाणमिति नाङ्गीकर्तव्यं। प्रमाणमेव न इत्यपि, यतोहि प्रत्यक्षमनुसृत्य खलु तत् प्रमाणम्। अनुमानमपि प्रत्यक्षमेव अनुसृत्य अथवा अनुमानमनुसृत्य। शब्दः अपि शब्देन कश्चन अनुमीयते, अतः तत्सर्वं प्रमाणमेव न। तत्र बाधः अपि असकृद्भवति इति तन्मतिः। न प्रत्यक्षेण सह एकम् अनुमानम् अङ्गीकर्तव्यम् इत्येवं रूपेण बौद्धाः एवं वैशेषिकाः प्रत्यक्ष अनुमानयोः द्वयोः प्रामाण्यम् उपपादयन्ति। एवं वैशेषिकः प्रत्यक्षम् एवम् अनुमानम् इति। सांख्याः एवं विशिष्टाद्वैतिनः प्रत्यक्षम् अनुमानम् एवं शब्दः इति। अनुमानेन सह शब्दमपि अङ्गीकुर्मः, तत् सांख्याः अपि अङ्गीकुर्वन्ति। यद्यपि प्रकृतिकारणवादिनः तथापि ते शब्दप्रामाण्यम् अङ्गीकुर्वन्ति। नैयायिकाः पूर्वोक्तरीत्या प्रमाणचतुष्टयवादिनः। एते चत्वार्येव किं चतुर्णां मध्ये चत्वारि प्रमाणानि यानि वर्तन्ते तेन सह अर्थापत्तिः एवं अनुपलब्धिः इति प्रमाणद्वयमधिकं द्वयं योजनीयम् इति प्राभाकरमीमांसकाः। अर्थात् आपद्यते इति अर्थापत्तिः। अत्र प्रवाहः वर्तते, तर्हि उन्नतप्रान्ते ऊर्ध्वदेशे कुत्रापि वर्षः अर्थात् सिद्ध्यति इत्यर्थः। एवम् अर्थापत्तिमपि प्रमाणरूपेण स्वीकृत्य उपपादनीयमिति प्राभाकरमीमांसकाः ते पञ्चप्रमाणवादिनः। अनेन सह अनुपलब्धिरपि इति अपरः मीमांसकः भाट्टमीमांसकः। योऽयम् अनुपलब्धिः अपि प्रमाणम्। अनुपलब्धिः नाम अभावः अपि प्रमाणम्। अत्र पुरतः घटः नास्ति, नाम किं गृह्यते? घटाभावः गृह्यते। घटाभावः कथं प्रमाणमभूत्? घटाभावः अत्र अस्ति इत्यत्र किं प्रमाणं? यद् घटस्य उपलब्धिः नास्ति तदेव प्रमाणम्। अनुपलब्ध्या एव घटाभावः सिद्ध्यति तत्र। अतः अनुपलब्धिः एव तत्र साधनम्, अन्यत् किमपि नास्ति। न प्रत्यक्षेण गृह्यते, प्रत्यक्षेण तु भूतलं गृह्यते, न अनुमानेन वक्तुं शक्यते, न उपमानेन, शब्दोऽपि न। अतः अनुपलब्ध्या एव तत्र गृह्यते। अतः अनुपलब्धिरपि एकं प्रमाणम् इति भाट्टमीमांसकाः। एकं तु अर्थापत्तिः प्रमाणम् इति प्राभाकरः। मीमांसकानां मध्ये एव एकः प्राभाकरमीमांसकः पञ्चप्रमाणवादी, अपरः भाट्टमीमांसकः षट्प्रमाणवादी। प्रमाणषट्कं सः अङ्गीकरोति। अनुपलब्धिमपि एकम्। एषः अर्थापत्तिः। एकः स्थूलः पुरुषः, देवदत्तः स्थूलः, परन्तु दिवा न भुङ्क्ते। अयं स्थूलः देवदत्तः दिवा भोजनं न करोति इति तं परिचाययति चेत् तेन किम् अर्थात् अस्मत्कृते सिद्ध्यति? स्थूलत्वं तु अस्ति, स्थूलत्वं तु भोजननिमित्तमेव भवेत्। दिवा न भुङ्क्ते इति चेत् रात्रौ भुङ्क्ते इति अर्थात् सिद्ध्यति। अतः रात्रिभोजनम् अर्थात् सिद्धम्। अतः अर्थात् आपद्यते, अर्थापत्तिः अपि एकं प्रमाणम् इति भाट्टानाम् अभिप्रायः, प्राभाकराणाम् अभिप्रायः। एवम् अर्थापत्तिः इति प्राभाकरः, एवं भाट्टाः मीमांसकः सः अनुपलब्धिः अपि एकमतिरिक्तम् उक्त्वा षट्प्रमाणं वदति।
एतेषां भाट्टानां सः अद्वैती अपि वर्तते। अतः भाट्टमीमांसकाः एवम् अद्वैतिनः इमौ द्वावपि षट्प्रमाणवादिनौ इति अङ्गीकर्तुं शक्यते, उपपादयितुं शक्यते। एतद्विना ऐतिह्यमपि एकं प्रमाणम् इति अङ्गीकुर्वन्ति। ऐतिह्यं नाम इतिहासः। इति एवं रूपेण ह आस प्रसिद्धरूपेण आसीदेव खलु। चक्रवर्ती श्रीरामचन्द्रः राजारूपेण अयोध्याक्षेत्रे आसीदित्यत्र किं प्रमाणम् इति चेत् इतिहासः एव प्रमाणम्। इति ह आस, इति आस ह इति प्रसिद्धौ। प्रसिद्धरूपेण एवं रूपेण आसीत् इति अनूचानरूपेण तत्कालात् एतावत्पर्यन्तम् उल्लिखितक्रमेण उपपादनक्रमेण परिरक्षणपुरस्सरम् उपपादयन्ति, प्रमाणादिपुरस्सरम्। अतः सः इतिहासः अपि एकं प्रमाणम्। अतिरिक्तं प्रमाणम् इति अनेन इतिहासः प्रमाणम् इति प्रमाणचतुष्टयवादिनः नाङ्गीकुर्वन्ति इति नार्थः। इतिहासः प्रमाणं, परन्तु तत् शब्दे एव अन्तर्भवति इति प्रमाणचतुष्टयवादिनाम् अभिप्रायः। शब्दात् पृथग्रूपेण उपपादयन्ति यते। अनुपलब्धिः प्रमाणं न इति नार्थः, अर्थापत्तिः प्रमाणं न इति नार्थः। अर्थापत्त्यनुपलब्ध्योः अपि प्रमाणरूपेण अङ्गीकारं कुर्वन्ति, परन्तु अतिरिक्तप्रमाणरूपेण न। प्रमाणचतुष्टयवादिनः ये परं नैयायिकाः तत् हनुमाने एव अन्तर्भवति इति तेषाम् अभिप्रायः। पौराणिकाः पुराणकथाश्रवणं कारयन्ति। पुराण उक्तपद्धत्या स्पष्टरूपेण अर्थावबोधादिकं कारयितव्यं। तत्र अनुमानादीनां तु प्रमाणं वर्तते एव। तद्विना इतिहासस्य कृते एकं प्रमुखं मुख्यं स्थानं दीयते चेत् तद्वारा पुराणम् अतिशायितं विजृम्भितं च भवति। अतिशायितविजृम्भितं भवति। किञ्चित् विशिष्टरूपेण तस्य वैभवः प्रकाशितः भवति। अतः इतिहासस्य कृते पृथक् प्रामाण्यम् अङ्गीकुर्वन्ति पौराणिकाः। न केवलम् इतिहासस्य कृते, सम्भवस्य कृतेपि एवं सम्भवः इत्थमभूत् तदपि प्रमाणम्। बहुत्र ग्रामादिषु इदानीम् एवं रूपेण कश्चन क्लेशः समागतः खलु, तत्कृते किं समाधानम् इत्येवं रूपेण प्रश्ने कृते तत्रत्याः केचन वृद्धाः एतादृशरूपेण कश्चन प्रसङ्गः इतः शतवर्षेभ्यः प्राक् आसीत्, तत्सन्दर्भे अस्माभिः इत्थमाचरितं, सः सम्भवः। तदानीम् एवं ज्येष्ठैः अनुसृतत्वात् अनुष्ठितत्वात् इदानीमपि अस्माभिः एवम् अनुष्ठेयम्। इतः शतवर्षेभ्यः प्राक् एकः अपरः महामारी व्याधिविशेषः आगतः, प्लेग् नामकः। तदानीमपि ग्रामे नगरे राज्ये मण्डले सर्वत्रापि सरण्योपसरण्य
जीवहान्यादिकं भवति स्म, नाशः भवति स्म, तदानीं मन्दिरादिषु दिव्यमङ्गलविग्रहस्य आराधनादिव्यवस्थादिकम् इत्थमनुष्ठितं ब्रह्मोत्सवः एव उपकल्पितः, अङ्गोत्सवः एवमासीत् इति कश्चित् तत्कालीनं सम्भवम् उपादाय उपपाद्य प्रमाणयति, तदानीं स च क्रमः इदानीं कोरोना महामारी सन्दर्भेपि अनुश्रीयते। तदानीं सः सम्भवः अपि एकं प्रमाणं। महायुद्धकालः आसीत्, युद्धकालः, तदानीम् आकाशे अपि बहुत्र महाबाम्ब इत्यादि उच्यते खलु, स्फोटकादीनां शब्दादिकमपि श्रुतिगोचरं भवति स्म इति कथयन्ति ते वृद्धाः। श्रुतिगोचरं भवति स्म, तत्सन्दर्भेऽपि मन्दिरादिषु अन्तः एव भगवतः दिव्यमङ्गलविग्रहस्य आराधनादिकं कर्तुम् अस्मत्कृते अनुमतिरासीत्। अस्माभिः सर्वैरपि मिलित्वा तत्रत्यैः तत्तत्कार्यादिकम् अनुष्ठितमेव। तदेव प्रमाणम् इदानीमपि, सम्भवः प्रमाणम्। अतः सम्भवः एकदृष्ट्या अनुमानमेव। एकः शब्दः शब्देन एवम् अनुमीयते, अनुमित्य अनुमान आधारेण इदानीम् अनुष्ठीयते। परन्तु योऽयं सम्भवः प्रधानः आसीत् तदाधारेणैव इदानीम् अनुष्ठीयते, तादृशसम्भवस्य कृते एकम् औत्कृष्ट्यम् उत्कृष्टं च स्थानं प्रदातुं तत् पृथक् प्रमाणम् इत्येवं रूपेण अङ्गीकुर्वन्ति एते पौराणिकाः। अतः प्रमाण अष्टकवादिनः पौराणिकाः। एवं प्रमाणानां विषये दार्शनिकानां मध्ये, प्रमाणसङ्ख्याविषये दार्शनिकानां मध्ये विभिन्नाः विप्रतिपत्तयः वर्तन्ते इत्यर्थः। तत्र एका कारिका, प्रत्यक्षमेकञ्चार्वाकाः कणादसुगतौ पुनः अनुमानञ्च तञ्चापि साङ्ख्याः शब्दश्च ते उभे नैयायिकैकदेशिनः अपि। तावत्पर्यन्तम् नैयायिक एकदेशिनः अपि उपमानञ्च केवलम्। नैयायिक एकदेशिनः उपमानमपि स्वीकुर्वन्ति। एकदेशिनः इत्युक्तं तत्र वैशेषिकाः नान्तर्भवन्ति। अतः अर्थापत्यासहितानि चत्वार्याहुः प्राभाकराः। अर्थापत्यासः चत्वार्याहत्य पञ्च, अभावषष्ठान्येतानि भाट्टाः वेदान्तिनस्तथा। अभावषष्ठानि, अर्थापत्तिः अनुपलब्धिः, अनुपलब्धिः एव अभावः, अभावः अपि एकं प्रमाणम् इति। वेदान्ते एकदेशिनः अद्वैतिनः इत्यर्थः। सम्भवैति ह्ययुक्तानि इति पौराणिका जगुः इति एतेषां प्रमाणानां विषये अथवा प्रमाणसङ्ख्याविषये विभिन्नानां दार्शनिकानाम् अभिप्रैतिः। त्रीण्येव प्रमाणानि इति सिद्धम्। तर्हि प्रथमं तु प्रत्यक्षं। किन्नाम प्रत्यक्षं, किन्नाम अनुमानं, किन्नाम शब्दः इति उक्तानां त्रयाणाञ्च प्रमाणानां लक्षणम् उपपादनीयम्। तस्य च लक्षणस्य लक्ष्ये समन्वयः कार्यः।
केवलं तावदेव तत्र तत्र अवान्तरभेदः अस्ति चेत् सोऽप्यवान्तरभेदः उपदर्शनीयः। तेषामपि प्रकाराणां स्वरूपं लक्षणादिकं च समन्वयपुरस्सरम् उपपादनीयं। तदग्रे आलोकयामः। सर्वप्रथमं प्रत्यक्षाख्यप्रमा यथार्थज्ञानं तस्य लक्षणं किं, तत्र वैविध्यं कीदृशं, कथञ्च तद्भवति इति आलोकयामः।